विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथ ध्यानम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिनिद्रानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम्। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपं दैत्यान्तं नमामि पुरुषोत्तमम्। ॐ नमो भगवते वासुदेवाय। अथ श्रीविष्णुसहस्रनामस्तोत्रम्। ॐ विश्वं विष्णुवषट्कारो भूतभव्यं भवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानः पुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्तानो भूतात्मा व्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्या पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्टा सविष्णस्तविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्धनः प्रभुतस्त्रीकगुप्धामा पवित्रं मङ्गलं वरम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञा कृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेखा प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः प्रशाकपिरमेयात्मा सर्वयोगविनिसृतः वसुर्वसुमना सत्या समात्मा संमिता समः अमोघपुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिश्रुतिश्रवः अमृतः शाश्वतस्ताणो वराराहो महातपः सर्वभः सर्वविद्वानो विश्वक्सेनो जनार्दनः वेदो वेदविदं व्यङ्गो वेदाङ्गो वेदवित् कविः लोकाध्यक्ष
दक्षसुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दंश्रच्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णु जगदादिजः अनगो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशो रमोगाशुचिरोचितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृदृक् महेश्वासो महीभर्ता श्रीनिवासा सतां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविन्दाम्पतिः मरीचित्तमनोहंसा सुपर्णो भुजगोत्तमः हिरण्यनाभसुतपा पद्मनाभा प्रजापतिः अमृत्युः सर्वदृक्सिंहा सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरतमो धाम सत्य पराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारतिः अग्रणे ब्राह्मणे श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षात् सहस्रपात् आवर्तनो निवृतात्मा संव्रता सम्भ्रमर्दनः संवर्तको वह्नि रनिलोदरणीधरः सुप्रसादा प्रसन्नात्मा विश्वदृग्विश्वभुक् विभुः सत्कर्ता सत्कृता साधु झन्नुनारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टाशिष्टकृच्छुचिः सिद्धार्था सिद्धसङ्कल्पा सिद्धिदा सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोधरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टा प्रकाशनः ओजस्तेजोदितिधरः प्रकाशात्मा प्रतापनः रद्दस्पष्टाक्षरो मन्त्रात् छन्दांशुस्पात्करद्युतिः अमृतांशुद्भवो भानो शशबिन्दु सुरेश्वरः औषधं जगतः सेतु सत्यधर्म पराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्त कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेष्ट शिखण्डेन हुषोरशः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युता प्रतितः प्राणा प्राणदो वासवानुजः अपां निधिरधिष्ठाना मप्रमत्त प्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्बानो राधिदेवा पुरन्दरः
अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलाशतावर्त पद्मे पद्मनिभेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भः शरीरभृत् महद्धीरध्वो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरवो भीमा समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानामिताशनः उद्भवक्षोभणो देवा श्रीगर्भा परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परदे परमस्पष्ट तुष्टपुष्टः शुभेक्षणः रामो विरामो विरतो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणदः प्रणवक्रतुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः काला परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणो प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टोभो धर्मयोगो महामतः नक्षत्रनेमि नक्षत्रे शमक्षामा समीहनः इज्जो महेजश्च क्रतुः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुवृतः सुमुखः सूक्ष्मा सुघोषः सुखदः सुरत् मनोहरो जितक्रोधो वीरबाहो विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशो विधाता कृतलक्षणः गभस्तिनेमि सत्त्वस्ता सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः दतपः सोमा पुरुजित्पुरुषोत्तमः विनयो जय सत्यसन्धो दाशार्हा सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः निधिरनन्तात्मा महोधरिशयोऽन्तकः अजो महार्ह स्वाभाव्यो जितमित्रप्रमोदनः नन्दनो नन्द सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः दशाध्यक्षो महाशृङ्गाकृतान्तकृत् महावराहो गोविन्द सुषेणः कनकाङ्गदी गविरो गहनो गुप्तश्चक्रगदाधरः वेदस्वाङ्गोजितः कृष्णो दृढः सङ्कर्षुणोच्युतः वारुणो वृक्षः
पुष्कराक्षो महामनः भगवान् वरहानन्दी हलायुधः आदित्यो ज्योतिरादित्य सहिष्णो गतिसत्तमः खण्डपरशो धारुणो द्रविणप्रदः दिवस्पृक् सर्वद्रव्यासो वाचस्पतिरयो निजः सामगा सामा निर्वाणं भेषजं विशत् सन्न्यासकृच्छमा शान्तो निष्ठशान्तिपरायणम् शान्तिदः कृष्णा कुमुदा कुवलेशयः गोहितो गोपतिर्गोप्ता वृषप्रियः अनिवर्ते निवृत्तात्मा संक्षिप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासा श्रीपति श्रीमदावरः श्रीश श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेया श्रीमान् स्वक्षस्वङ्गश्यतानन्दो नन्दिर्ज्योति गणेश्वरः विदितात्मा विधेयात्मा चिन्न संशयः उदीर्ण सर्वतश्चक्षु रणीश शाश्वतस्थिरः भूषणो भूतिर्विशोकाशोकनाशनः अर्चिष्मानर्चिता कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नो कालनेमिनिहावीरा शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवाक्केशिः हरिः कामदेवा कामपाला कान्ताकृतागमः अनिर्देशवपुर्विष्णो वीरोऽनन्तो धनञ्जयः ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महातेजा महोरगः महाक्रतु महायज्वा महायज्ञो महाहविः सव्यस्तव प्रियस्तोत्रम् स्तोतारणप्रियः पूर्णपुरैता पुण्या पुण्यकीर्तिरनामयः मनोजवस्ते सकरो वसुरेता वसुप्रदः दो वासुदेवो वसुर्वत्सुमनाहविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः सेनो यदुश्रेष्ठा सन्निवासासु यामुनः भूतवासो वासुदेवा सर्वासु निलयो नरः दर्पदो द्रप्तो दुर्धरोतापराजितः विश्वमूर्तेरमूर्ति दीप्तमूर्तेरमूर्तिमान् अनेकमूर्तिरव्यक्ता शतमूर्ते शताननः एको नैकस्ववक्तव्यम् यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः वर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदे वीरः विषमशून्यो ग्रताशीरचलच्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधजो धन्या सत्यमेधाधराधरः वृषोदितिधरः सर्वशस्त्रं दधापरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहो चतुर्व्यूहश्चतुर्ग्रतिः चतुरात्मा चतुर्भावा चतुर्वेदा विदेकपात् भक्तो
दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरवासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतन्तो सन्तो वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः सुन्दर सुन्दो रत्ननाभा सुलोचनः अर्को वाजसना शृङ्गी जयन्ता सर्वविजयी सुवर्णबिन्दुरक्षोभ्या सर्ववागीश्वरेश्वरः महारथो महाभर्तो महाभूतो महानिधिः कुमुद कुन्दर कुन्द पर्जन्य पावनो निरः अमृतांशोऽमृतवपुः सर्वज्ञ सर्वतोमुखः सुरता सिद्ध शत्रुजिश्चत्रुतापनः निग्रभो दुम्बरो शस्ता शानुराम्रानिशोधनः सहस्राक्षी सप्तजिह्वा सप्तैदा सप्तवाहनः रणभो चिन्त्यो भयकृद्भयनाशनः अनुद्बृहत्सनकुलो गुणधन्निर्गुणो महान् अदतस्वदतस्वास्य प्रावंशो वंशवर्धनः पारवृत्कथितो योगी योगीश सर्वकामदः आश्रमश्रमणक्षामा सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमैतादमः अपराजिता सर्वसहो नियन्ता नियमो यमः सात्विका सत्य सत्यधर्मपरायणः अभिप्राया प्रिया घोरा प्रियकृत्प्रीतिवर्धनः विहाय स गतिर्ज्योतिः सुरुचि हुत भुग्विभुः रविर्विरोचना सूर्या सविता रविरोचनः अनन्तो हुत भुग्भोक्ता सुखदो नैकजो व्रजः अनिर्विण्णा सदा मर्षि लोकाधिष्ठानमद्भुतः सनतनातमा कपिलः कपिरव्ययः स्वस्ति दस्वस्ति कृस्वस्ति स्वस्ति भुक्स्वस्ति दक्षिणः अलौद्रकुण्डले चक्रे विक्रमोर्जितशासनः शब्दातिगा शब्दसः शिशिरा शर्वरीकरः अक्रूरापेशलो दक्षो दक्षिणक्षमिणाम्बरः विद्वतमो वेदभया पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षण सन्तो जीवन पर्यवस्थितः अनन्तरूपोऽनन्तर्षि जितमन्योर्भयापः चतुरश्लोकभीरात्मा विदिशो व्यादिशो दिशः भूर्भवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर् भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासा प्रजागरः ऊर्ध्वगः सत्पथाचारा प्राणदा प्रणवप्पणः प्रमाणं प्राणनिलया प्राणप्रत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिवः स्वस्तुरुस्तारः सविता प्रपितामहः यज्ञो यज्ञप्रतियज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यज्ञे यज्ञभुग्यज्ञसाधनः यज्ञान्तकृज्यज्ञगुह्य मन्नमन्नादयेव च आत्मयोनि स्वयं जातो वैकानः सामगायनः देवकी नन्द
वन्दनस्रष्टा हितेशा पापनाशनः शङ्खब्रह्मन्दकी चक्रे शार्ङ्गधन्वागदाधरः रताङ्गपाणिरक्षोभ्या सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम इति वनमाले गदेशान्वी शङ्खे चक्रे च नन्दके श्रीमन्नारायणो विष्णोर्वासुदेवो